सुखं दुःखं भवो भावः भयं च भयमेव च अहिंसा समता मद्भावा मानसा जाताः येषां लोकरिमा प्रजाः मत्सर्वं प्रवर्तते इति मत्वा भजन्ते माम् उदा भावसमन्विताः मच्चित्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगन्धं येन मां प्रयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयाम्यात्मभावस्तः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रमे सर्वमेतदृतं मन्ये यन्मां वदसि पुरुषोत्तम भूतभावनभूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण दिव्याध्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां संव्याप्य तिष्ठसि कथं विद्यामहं योगिं त्वां सदा परिचिन्तयन् केषु केषु च धान्यतः पुरश्रेष्ठा नास्यन्तो विस्तरस्य मे अहमात्मा धराकेश सर्वभूतामहं विष्णुः ज्योतिषां प्रविदं शुभान् मरीचिर्मरुतामस्मि नक्षत्र